येनाक्षरसमाम्नायमधिगम्य महेश्वरात् व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं मुच्यते। साम्प्रतं जानपदकुण्ड इत्यादि सूत्रमार्गमस्ति। ह्यः वयं सूत्रार्थं दृष्टवन्तः। तस्यैव पुनः इदानीं वयं जानपदगुण्डगोडस्थलभाजनागकालदीलकुशकामुककबरा वृत्यमत्रावपना कृत्रिमाश्राणास्थौल्यवर्णानाच्छादनायो विकार मैथुनेच्छा केशवेशेषु सूत्रं दृष्टमस्माभिः। एकादश प्रातिपदिकानि तत्र दत्तानि सन्ति। तेभ्यः प्रातिपदिकेभ्यः वृत्त्यादिषु अर्थेषु नीपप्रत्ययः भवति इति तत्र उक्तम्। वृत्त्याद्यर्थे तत्र भवति, कारण एकादश प्रातिपदिकानि सन्ति। तस्माद् यथा संख्यं तत्र वृत्त्यादि अर्थाः, तेषु अर्थेषु नीष् प्रत्ययः स्यात् इति उक्तम्। येभ्यः एकादशभ्यः प्रातिपदिकेभ्यः क्रमात् वृत्त्यादिषु अर्थेषु नीष् स्यात् इति अस्ति। इदानीम् अस्माभिः एकैकस्य उदाहरणस्य विवरणं करणीयमस्ति। तर्हि तत्र सूत्रविवरणम् एतावदेव अस्ति। एभ्यः एकादशभ्यः प्रातिपदिकेभ्यः क्रमात् इति अस्ति। तत्र मनोरमायां सिद्धान्तकौमुद्यां क्रमात् वृत्त्यादिषु अर्थेषु नीष् स्यात् इति उक्तम्। जनपदादिभ्यः एकादशभ्यः प्रातिपदिकेभ्यः एकादश वृत्त्यादिषु अर्थेषु यथासंख्यं नीष् भवति। एवं तस्य विवरणमस्ति। सूत्रस्य अर्थः वृत्तिः एव अस्ति। वर्तते अनया इति वृत्ति, जीविका इत्यर्थः। जीविका इत्यर्थः, वृत्ति नाम जीविका। तत्र वृत्ति इति शब्दस्य व्युत्पत्तिः नाम वर्तते अनया। वर्तते अनया इति वृत्ति। एवं तस्य विग्रहवाक्यम्। तस्मात् तर्हि वृत्त्यर्थे जीविका इत्यर्थे तत्र किं भवति? यदा जनपदम् इति शब्दः अस्ति, जनपदम् इति शब्दस्य कः अर्थः भवति? जनैः पितृपितामहादिभिः पद्यते गम्यते यः देशः सः जनपदः इति। जनपदशब्दस्य एवं व्युत्पत्तिः अस्ति। किमस्ति? जनैः इत्युक्ते जनैः नाम पितृपितामहादिभिः पद्यते। पद्यते इत्युक्ते गमनार्थकधातुः अस्ति। पदधातु गत्यर्थकधातुः। पद्यते इत्युक्ते गम्यते। तर्हि जनैः पितृपितामहादिभिः पद्यते गम्यते यः देशः सः जनपदः इत्युच्यते। जनपदः इत्युच्यते। कप्रत्ययान्तः शब्दः। कप्रत्ययान्तः शब्दः खजर्थे कविधानम् इति नियमः। जनपदे भव इत्यर्थे, जनपदे भव इत्यर्थे उत्सादिभ्यो अन्य आदिवृद्धि तत्र नीपु प्रत्ययः भवितुमर्हति।
जानपदशब्दः जानपदशब्दः अस्ति। जानपदशब्दः अञन्तशब्दः, तद्धितान्त अन्य प्रत्ययान्तशब्दः। जानपद इति उत्सादिभ्यो अन्य उत्सादिगणः अस्ति। उत्सादिगणे पठितः अयं शब्दः जानपदशब्दः। जनपदशब्दः तत्र उत्सादिगणः। तर्हि अन्यप्रत्ययान्तः तद्धितरूपमस्ति जानपद इति शब्दः। तर्हि अन्यप्रत्ययान्तः भवति चेत् तत्र स्त्रीत्वविवक्षायां ठिट्ठाणञ् इति सूत्रेण तत्र ङीप् प्रत्ययः भवितुम् अर्हति। तदेव उत्सादिपाठात् अङ्गीकृते ङीपाद्युदान्त उदात्तत्वं भवति इति भवति। स्वरविषयः एषः। ङीप् प्रत्ययः भवति। जानपदशब्दात् ठिट्ठाणन्द्वयसच् मात्रच् इति सूत्रेण ङीप् प्रत्ययः भवितुम् अर्हति। तं बाधित्वा अनेन सूत्रेण ङीष् प्रत्ययः भवति। स्वरभेदः अन्यत् किमपि नास्ति, स्वरभेदः अस्ति तत्र। ङीप् प्रत्ययः भवति। ङीप् प्रत्ययः भवति चेत् तत्र अनुदात्तौ सुप्पितौ इति अनुदात्तान्तः भवति। अनुदात्तान्तः शब्दः भवति। ङीप् प्रत्ययः भवति चेत् ङीष् प्रत्ययः भवति चेत् अन्तोदात्तः भवति। अन्तोदात्तः भवति। अन्यत् किं भवति, प्रत्ययस्वरः से अन्तोदात्तत्वं भवति, अन्यत् सर्वम् आद्युदात्तं भवति इति भेदः अस्ति। स्वरभेदः इति सामान्यतः अवगच्छतु। ङीप् प्रत्ययः ङीषु प्रत्ययः, एतयोः मध्ये प्रयोगे रूपे शब्दस्वरूपे किमपि कोऽपि भेदः नास्ति, केवलं स्वरभेदः अस्ति। उदात्त अनुदात्त विषयेषु तत्र भेदः अस्ति। तदर्थमेव अत्र एतस्य प्रत्ययस्य विधानम् इति अवगन्तव्यम्। तर्हि जानपदशब्दः, जानपदशब्दात् वृत्ति अर्थे, जानपदशब्दात् वृत्त्यर्थे इति विवरणं जातं। वृत्त्यर्थे ङीष् प्रत्ययः भवति। प्रक्रिया तु सरला अस्ति। प्रक्रिया तु एतावत् किञ्चित् सर्वसमानमस्ति। अत्र बहु वैशिष्ट्यमस्ति, तत्र विवरणं करिष्यामि, अन्यथा तु आवश्यकता नास्ति। जानपद इति शब्दः, जानपद इति शब्दः भवति। जानपदशब्दात् ङीष् इति प्रत्ययः। जानपदशब्दात् ङीष् प्रत्ययः भवति चेत् यस्यति च इति अकारलोपः भवति। तर्हि किं भवति, जानपद इति भवति, ई भवति, मिलित्वा जानपदी इति प्रातिपदिकं भवति। जानपति इति प्रातिपदिकं। जानपति इति प्रातिपदिकात् सुप्रत्ययः, सुप्रत्ययः सुप्रत्ययः भवति चेत् तस्य हल्ङ्यादिलोपे जानपति इति एकं रूपं पश्यामः। अन्य सर्वं समानमस्ति। शब्दस्य विवरणं करिष्यामि। प्रक्रिया तु एवमेवं सर्वत्र गच्छति। अकारान्तप्रातिपदिकं भवति, अकारान्तप्रातिपदिकात् ई भवति चेत् एवमेव प्रक्रिया भवति सर्वत्र जानपति इति। एवम् अन्यशब्दाः अपि भवन्ति। अपरः शब्दः अस्ति, द्वितीयः शब्दः अस्ति कुण्डशब्दः। कुण्डशब्दः, कुण्डशब्दात् कस्मिन् अर्थे, अमत्र इत्यर्थे। कुण्डशब्दः, कुण्डशब्दात् पश्यतु, अत्र कुण्डशब्दात् अमत्रम्, अमत्रम् इति पात्रविशेषः, पात्रार्थः। तत्र अमरकोशे अस्ति पिठरं, स्थाली, उखा, कुण्डम् इति अमरकोशः। तत्र कुण्डशब्दस्य एवम् अर्थः अस्ति। तत्र कुण्डशब्दः, कुण्डशब्दस्य भिन्नभिन्न अर्थाः सन्ति। तत्र कस्मिन् अर्थे, पात्रविशेषः, पात्रविशेषः, पात्रविशेषः इत्युक्ते तत्र वयं जानीमः पुरातनकाले यत् किं वदति, दधि इत्यादिकं स्थापयितुं मृत्तिकया निर्मितं पात्रं भवति स्म। तस्मिन् पात्रे दधि इत्यादिकं स्थापयति स्म। तर्हि तस्य पात्रस्य नाम अस्ति कुण्डम् इत्युच्यते। पात्र अमत्रम्, अमत्रम् इति पात्रम् इत्यर्थः। अमत्रम् इति नाम पात्रम् इत्यर्थः। तर्हि यदा यदा मृत्तिकया निर्मित दध्यादिकं स्थापयितुं यत् पात्रमस्ति तस्मिन् अर्थे तस्य प्रयोगः, तस्मात् ङीष् प्रत्ययः भवति। कुण्डी इति प्रयोगः भवति। कुण्डशब्दः वस्तुतः नपुंसकमस्ति, तथापि तत्र स्त्रीलिङ्गे अपि तस्य प्रयोगः अस्ति इति एतेन ज्ञापयति। वस्तुतः एवमस्ति। तत्र कुण्डी इति अमत्रं चेत् इति अस्ति। पश्यतु,
तत्र एवं कुण्डी कमण्डलौ जारात् पतिपत्नी सुते पुमान् इति कमण्डलरूपार्थे नित्यस्त्रीलिङ्गं भवति। तत्र भिन्न भिन्न अर्थेषु तस्य प्रयोगः अस्ति। अत्र तु पात्रार्थे अमत्रार्थे कुण्डशब्दात् ङीष् प्रत्ययः भवति। तर्हि कुण्डशब्दात् ङीष् प्रत्ययः भवति चेत् कुण्ड इ कुण्डी इति रूपं भवति। एतद् भिन्नार्थे एतस्मात् भिन्नार्थे अर्थात् तदेव कुण्डा अन्या अर्थात् अमत्रम् इति अर्थः नास्ति। अन्येषु अर्थेषु तत्र किं भवति अन्येषु अर्थेषु टाप् प्रत्ययः भवति कुण्डा इति भवति। केवलम् अमत्रार्थे कुण्डी इति शब्दः भवति अन्यार्थेषु कुण्डा इति शब्दः भवति इति तत्र तत्र किमर्थमिति तत्र शब्दस्य निष्पत्तिरपि अस्ति। कुडिदाहे इति धातुः अस्ति। कुडिदाहे कुडिदादे दाहे इति धातोः तत्र तत्र किमस्ति इतितोनुं धातोः इति सूत्रमस्ति। इतितोनुं धातोः इति सूत्रेण तत्र किं भवति तत्र नुमागमः भवति। नुमागमः भवति नुमागमः भवति चेत् कुण्डशब्दः निष्पद्यते। तदा कुण्डशब्दः निष्पद्यते अप्रत्ययः भवति। अप्रत्ययान्तः शब्दः तत्र किमस्ति गुरोश्चहलः इति तत्र नियमः। गुरोश्चहलः इति नियमेन तत्र अप्रत्ययः भूत्वा कुण्ड इति शब्दः निष्पद्यते। कुण्ड इति शब्दः निष्पद्यते अर्थात् एतस्य हवनकुण्ड इत्यादि प्रयोगः भवति। तर्हि एवमपि तत्र अर्थः अस्ति। तर्हि अमत्र अर्थे तु कुण्डशब्दः नित्यस्त्रीलिङ्गम् अस्ति। अस्तु तावदेव वक्तव्यमस्ति। अग्रिमं किमस्ति एकक्षणम् एकैकं पश्यामः वयम्। अग्रिमः शब्दः गोणशब्दः। गोणशब्दः गोणशब्दः कस्मिन् अर्थे भवति? गोणशब्दस्य किमस्ति कः अवपन अर्थे भवति गोणशब्दस्य प्रयोगः। गोणशब्दात् आवपनम् इत्यर्थे। आवपनं नाम ओप्यते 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 इति निक्षिप्यते इत्यर्थः। ओप्यते इत्युक्ते निक्षिप्यते इत्यर्थः। ओप्यते ओप्यते इति निक्षिप्यते निक्षिप्यते अथवा ओप्यते धानादिकम् अस्मिन् इति अधिकरणार्थे ल्युट् प्रत्ययान्तः शब्दः अस्ति आवपनम् इति। आ उपसर्गपूर्वक वप् तत्र कथम् एवं आवपनम् इति भवति तस्य अर्थः। आवपनम् इत्युक्ते तस्य आशयः नाम यद् धान्यादिकं स्थापयितुं यद् बोरा इति वयं वदामः गोणी, तत् गोणी इति उच्यते संस्कृते। गोणी इति बोरा इति वयं वदामः। यद् धान्यादिकं वयं स्थापयामः तस्य नाम अस्ति गोणी इति। गोणी इति तस्य अर्थः गोणी इति। तत्र गोणी इत्यर्थे गोणशब्दात् किं भवति इत्युक्तं गोणशब्दात् आवपनम् इत्यर्थे ङीष् प्रत्ययः भवति इति। आमन्त्रयति इत्यर्थेपि अस्ति। अन्यत्र तु अन्यार्थेषु तु तस्मात् भिन्नार्थे टापु प्रत्ययः भूत्वा गोणा इति रूपं भवति। केवलं बोरा इत्यर्थे यद् अनाज इत्यादिकं स्थापयति धान्यादिकं यत्र स्थापयति तादृश एतद् किञ्चित् सञ्चिका तादृशमस्ति गोणी इति भवन्तः जानन्ति। तर्हि अत्र पश्यतु ओप्यते निक्षिप्यते अस्मिन् इत्यर्थे आङ् पूर्वक वपेः ल्युट् इति आवपनम् इति शब्दस्य विवरणम् एवमस्ति। आवपनम् इत्युक्ते ओप्यते निक्षिप्यते अस्मिन् इत्यर्थे आङ् पूर्वात् गोणा अन्या इति गोणा इति एतद् विहाय कस्याश्चित् नाम इत्यपि भवितुमर्हति। यदि कस्याः अपि नाम स्थापितमस्ति गोणा इति तर्हि स्त्री अस्ति सा, तर्हि गोणा इत्येव भवति। गोणी इति न भवति। गोणी इति तस्याः नाम न भवति, गोणा इत्येव भवति।
तर्हि एवं तस्य नियमः अस्ति। केवलम् आवपनार्थे गोणी इति भवति, आवपनार्थे गोणी इति भवति, अन्येषु अर्थेषु न भवति इति अस्ति। तर्हि तावदस्ति। अग्रे अग्रे गच्छामः वयं। तत्र इतोपि किम् अग्रिमशब्दः अस्ति, स्थली इति शब्दः। गोणशब्दस्य एवमपि अस्ति, गुण आमन्त्रणे इति धातुः अस्ति, गुण आमन्त्रणे इति धातुः अस्ति। गुण आमन्त्रणे इति धातोः तत्रापि एवमस्ति, चुरादिगणीय धातुः अस्ति, गुण आमन्त्रणे इति गोणयति इति प्रयोगः भवति। गोणयति, गोणयति इत्युक्ते आमन्त्रयति इत्यर्थः। गोणयति इत्युक्ते आमन्त्रयति इत्यर्थः। कर्तृर्थे नन्दिग्रहि पचातिभ्यो लुणिन्यचः इति सूत्रेण तत्र अच् प्रत्ययः भवति। तर्हि अच् प्रत्ययः भूत्वा तत्र गोणशब्दः निष्पद्यते। गुणधातोः अच् प्रत्ययान्तः गोण इति शब्दः अस्ति। तस्मात् स्त्रीतो विवक्षायां टापु प्रत्ययः भवति, गोणा इति रूपं भवति। कस्यचित् नाम भवति चेत्, कस्याश्चित् नाम भवति चेदपि गोणा इति भवति इति अहम् उक्तवान्। एतदपि भवति, इत्युक्ते गुण आमन्त्रणे इति धातोः एवं गोणशब्दः निष्पद्यते, तस्य स्त्रीतो विवक्षायां गोणा इति भवति। अन्यथा आवपनार्थे गोणी इति भवति इति किञ्चित् विशेषविवरणम् अस्ति तत्र। तदनन्तरम् अग्रिमः शब्दः स्थली इति शब्दः अस्ति। स्थली कुडिदाहे दियापोद् अत्र अस्ति। पश्यतु, गोणी आवपनं चेत् गोणा अन्या, स्थली अकृत्रिमा चेत् स्थला अन्या इति अस्ति। स्थला अन्या। स्थली इति शब्दः, स्थल शब्दः स्थलस्थाने इति धातु, स्थलस्थाने इति धातोः निष्पन्नः शब्दः। स्थलस्थाने इति तत्र किमस्ति, स्थली इत्यस्य भूमिः इत्यर्थे अत्र भवति। भौवादिकधातु कप्रत्ययः। तदनन्तरं तत्र यदा यस्याः भूमेः परिष्कारः न कृतः, अपरिष्कृता भूमि, अकृत्रिमा भूमि इत्यर्थः। अकृत्रिमार्थे स्थली अकृत्रिमा चेत् स्थली इत्युच्यते। यदि तत्र परिष्कारादिकं कृत्वा, यदा वयं वदामः खलु, यदा इदानीं यदा किञ्चित् पुरातनस्थानानि स्वीकृत्य जनाः तत्र तत्र फ्लाट्स् निर्माणं कुर्वन्ति इत्यादिकं कुर्वन्ति, तत्र भूमेः तत्र परिष्कारः क्रियते, भूमेः परिष्कारः क्रियते। तत्र एकैकं तत्र निर्माणं कुर्वन्ति, एतत् कुर्वन्ति, तत् कुर्वन्ति। तर्हि सा भूमिः अस्ति कृत्रिमा भूमिः। यत् नेचुरल् अस्ति, यथा पूर्वमस्ति, तादृशभूमिः अस्ति अकृत्रिमा इति उच्यते। अत्र अकृत्रिमा इत्यस्य सः आशयः तत्र दत्तः अस्ति। अकृत्रिमा इति यदा यदा तत्र सैषा स्थली यत्र विचिन्वता त्वाम् इति कुत्रचित् एकः प्रयोगः तत्त्वबोधिनी ग्रन्थे दत्तः अस्ति। तत्र एवम् इत्युक्ते एतत् सर्वं नेचुरल्, यत् प्रकृतं निसर्ग यदस्ति तद्भूमि, तत् तादृशार्थे स्थली इति प्रयोगः। यदि कृत्रिमम् अस्ति चेत्, तत्र भूमिः अस्ति चेत् तत्र ङीष् प्रत्ययः न भवति। तत्र किं भवति, तत्र तु स्थला इति टाबन्तशब्दः भवति, तत्र टापु भवति। तर्हि एवं तस्य प्रयोगः। तर्हि स्थलशब्दात् कस्मिन् अर्थे, स्थलशब्दात् किं कस्मिन् अर्थे भवति इति उक्तं, स्थलशब्दात् अकृत्रिमार्थे, स्थलशब्दात् अकृत्रिमार्थे ङीष् प्रत्ययः भवति। तर्हि स्थली इति रूपं। प्रक्रिया तु अहम् इदानीं वदामि इति उक्तं, कारणम् एवमेव, यदि भवन्तः एकवारं द्रष्टुम् इच्छन्ति, यदा स्थल इति शब्दः भवति तदा ङीष् प्रत्ययः भवति, यस्येति च इति अकारस्य लोपः भवति, मिलित्वा किं भवति, स्थली इति भवति। तस्मात् सुप्रत्ययः, तदनन्तरं पुनः स्थली इति। एवं सर्वेषामपि रूपाणाम् एवमेव अकारान्तशब्दानाम् एवमेवं रूपं भवति। भवन्तः स्वयं कर्तुं शक्नुवन्ति, तत्र मम विवरणस्य आवश्यकता नास्ति। अस्तु,
तर्हि अग्रे गच्छामः। अग्रिमः शब्दः अस्ति भाजी इति शब्दः। भाजी इति यदा वयं भाजी इति प्रतिदिनं शृणुमः, भाजी भाजी इति रोड् मध्ये, तत्र भाजशब्दः, परन्तु तद् भाजी नास्ति संस्कृते, तद् कच्चा अस्ति। श्राण अस्ति भाजी संस्कृते, अर्थात् यद् पक्वम् अस्ति। श्राण इत्युक्ते कः अर्थः? श्राण इत्युक्ते पक्वम् इत्यर्थः। यदा पाकं कृतमस्ति, पका हुआ, पाकं कृत इति तादृश वस्तुविशेषः भाजी इत्युच्यते। श्राणा, श्रणार्थे। श्राण इत्युक्ते श्रणार्थः इति तत्र तस्य पाकः जातः इत्यर्थे तस्य प्रयोगः। यवागूरुष्णिका श्राणा इति। श्राणा इति शब्दस्य कश्चन विशेषार्थः अस्ति। यवागु इत्युच्यते। यवागु, यवागु इत्युक्ते उष्णिका इति। वयं यदा अधिकं जलं स्थापयित्वा ओदनं कुर्मः खलु, तत्र जलयुक्तम् ओदनं, तत्र भवतां भाषायां पेस् इत्यादि किमपि, पेस् इत्यादि किमपि अत्र जनाः वदन्ति, अहं न जानामि, परन्तु तत्र अस्ति। यदा तत्र जलयुक्तम् ओदनं, तद् यदा कदाचित् रोगकालः भवति, पीडा भवति, उदरपीडा भवति, ज्वरः भवति चेत् जनाः तत् स्वीकुर्वन्ति। तदस्ति, तस्य नाम अस्ति श्राणा इत्युच्यते। श्राणा इत्युच्यते, यवागु इत्युच्यते, उष्णिका इत्युच्यते। एतत् सर्वं तस्य पर्यायशब्दाः। तर्हि तत्र यदि किमर्थम् इत्युक्ते श्रा इति धातुः अस्ति। श्रा धातोः क्तप्रत्ययान्तः शब्दः श्राण इति। श्रा धातोः क्तप्रत्ययान्तः शब्दः अस्ति श्राण इति। तत्र तकारस्य नकारादेशः भवति। श्राण इति शब्दः पक्व इत्यर्थे प्रयुज्यते। तर्हि यदा अन्येषु अर्थेषु भाजा इति भवति, अन्येषु अर्थेषु भाजा इति भवति। किमर्थं? यदा मूलतः स शब्दः भज धातोः निष्पद्यते। भज धातु, भज धातोः भज्यते, भज्यते सेव्यते, भज्यते इति सेव्यते, भज सेवायाम् इति कर्मार्थे खञ् प्रत्ययान्तः शब्दः एषः। अनन्तरं तत्र स्त्रीलिङ्गे तु भाजी इति प्रयोगः भवति। अर्थात् श्राणार्थे भाजी इति। भाजशब्दः, भाजशब्दात् किं भवति? भाज इति तत्र एवं भवति, एवं प्रातिपदिकं भवति, भाजी इति प्रातिपदिकम् एवं। तर्हि एवं तस्य प्रयोगः, एवं भाजी इति प्रयोगः। तदनन्तरं तत्र प्रत्ययः, प्रत्ययस्य एतदस्ति खलु, किं सूत्रमस्ति तत्र? संयोगादेरातो धातोः यण्वतः इति। रैट्, संयोगादेर्धातोः यण्वतः इति सूत्रेण तत्र किं भवति? श्राण इति तकारस्य नकारादेशः। अग्रे गच्छामः। पुनः किमस्ति? नाग शब्दः। नागशब्दस्य, नागशब्दः, नागशब्दात् कस्मिन् अर्थे? नागशब्दात् स्थौल्ये अर्थे। नागशब्दात् तत्र नाग इति शब्दः नागशब्दात् स्थौल्ये अर्थे। स्थौल्यम् इत्यर्थः। स्थौल्यार्थे नागी इति प्रयोगः भवति। नागी इति प्रयोगः तद् वस्तुतः लक्षणया स्वीकरणीयमस्ति। यदा स्थूला स्त्री इत्यर्थः नागी इत्युक्ते, स्थूला स्त्री इत्यर्थे नागी इति प्रयोगः भवति। न गच्छति इति नगः। नग इति वस्तुतः पर्वतः। नग इति पर्वतः, पर्वताकारा स्त्री अस्ति चेत् नागी भवति इति तस्य इति अहं न वदामि, अत्र पुस्तके अस्ति, तत्र एवमस्ति नागा अन्या इति। भवन्तः यदा टेक्स्ट् मध्ये अस्ति नागशब्दः गजवाची अस्ति, गजवाची अस्ति। नागशब्दः, नागशब्दस्य एकः पर्यायः अस्ति। किमस्ति? नागशब्दस्य गजः इत्यपि अर्थः अस्ति खलु, गजः इत्यपि अर्थः अस्ति नागशब्दस्य। गजवाजी नागशब्दः स्थौल्यगुणयोगात् अन्यत्र प्रयुक्त इति उदाहरणं। यदा तत्र वयं यदा काचित् अस्ति सा गजवत् स्थूला अस्ति, तर्हि स्थौल्यगुणयोगात्, गजे स्थौल्यगुणः अस्ति, स्थूलता अस्ति, सः गुणः अन्यत्रापि दृश्यते। स्थौल्यगुणयोगात्
अन्यत्र प्रयुक्त इति उदाहरणम्। यदा एवमस्ति नागी इति प्रयोग तत्र सर्पवाची तु नागशब्दः अस्ति। सर्पवाची इति तस्मिन् अर्थे स्वीक्रियते दैर्घ्यगुणयोगात् अन्यत्र प्रयुक्तः प्रत्युदाहरणम् इति। तत्र नागा इति भवति, तत्र नागा इति भवति, नागी इति प्रयोगः न भवति, अन्यर्थं। सर्पवाची तु दैर्घ्यगुणयोगात् अन्यत्र प्रयुक्तः प्रत्युदाहरणम् इति उक्तम्। तर्हि नागी इति नागशब्दः अर्थात् गजवत् स्थौल्यं यस्याः अस्ति सा इत्यर्थे तत्र नागी इति प्रयोगः भवति। स्त्री यदा दीर्घतां दर्शयति दैर्घ्यं दर्शयति चेत् तस्मिन् अर्थे लक्षणया प्रयुज्यते गुणयोगात् सर्पवाची अस्ति तादृशम् अस्ति चेत् नागा इति प्रयोगः भवति। प्रक्रिया तु स्पष्टा अस्ति। नागशब्दात् ङीष तर्हि नागशब्दात् ङीष् नागी इति रूपं भवति। काली वर्णः चेत् काली इति शब्दः कालशब्दः काली इति अस्ति। तत्र कालशब्दात् कस्मिन् अर्थे वर्णार्थे काली इति प्रयोगः भवति। अन्यत्र तु काला इति प्रयोगः भवति। काली काला इति अस्ति। रङ्गार्थे ङीष् प्रत्ययः भवति। यदा वयं जानीमः न कालशब्दः अनेकार्थः अस्ति। तत्र अनेकार्थः अस्ति। तत्र काली इत्युक्ते या कृष्णवर्णीया अस्ति सा काली इति। महाकाली इत्यादि प्रयोगः अस्ति खलु। महाकाली कालीदेवी इत्यादि प्रयोगः तत्र एतदर्थमस्ति। अर्थात् या कृष्णवर्णीया अस्ति सा काली इत्युच्यते। तत्र यदि कालशब्दः वर्णवाची नास्ति, कालशब्द यदा यमः अस्ति, कालः इत्युच्यते खलु यमः, तर्हि तस्मिन् अर्थे अस्ति चेत् तस्य स्त्रीत्वे तु किं भवति काला इति भवति। काला इति भवति। तत्र यदि कस्यापि महिलायाः नाम स्थापितमस्ति इति चिन्तयतु काला इति, तर्हि काली इति न भवति, काला इत्येव भवति, काला इत्येव। तर्हि एवं तत्र प्रयोगे भेदः अस्ति। वर्णवाची अस्ति स्त्रीत्वविवक्षायां काली, अन्येषु अर्थेषु काला इति भवति। नीली अनाच्छादनं चेत् नीला अन्या इति अग्रिमः प्रयोगः। यदि आच्छादन भिन्ने अर्थे, आच्छादनं नाम यदा वयं ओढ्ना इति वदति खलु, ढक्ना ओढ्ना इत्यादि अर्थः, यदा आच्छादनं करोति इति, तद् भिन्नार्थे अनाच्छादनम् इत्यर्थे, अनाच्छादने अर्थे इति आशयः। अनाच्छादने अर्थे आशयः। नीली इति प्रयोगः भवति। नीली यदा आच्छादन भिन्न अर्थे ङीष् प्रत्ययः भवति। यदा नीली गाय एवमस्ति खलु, नीली गाय इत्यादि प्रयोगः भवति। तत्र एवं प्रयोगः। प्राणिनी औषधौ प्राणिनी चैव स्यात् इत्यर्थः अनाच्छादनार्थः। एवं प्रयोगः भवति अन्येषु अर्थेषु। यदा तत्र अन्येषु अर्थेषु नीला इत्येव प्रयोगः भवति। यदि एकत्र एका कुण्डी अस्ति, तस्याः वर्णः नीलवर्णः अस्ति, तर्हि नीली कुण्डी इति प्रयोगः भवति। तर्हि एवमेव तत्र नीलाद औषधौ प्राणिनि च इति तत्र शब्दः अस्ति। यदा तत्र स्पष्टमस्ति, अर्थात् नीलशब्दात् औषधि अनन्तरं प्राणि, एतेषु अर्थेषु सामान्यतः किं भवति, ङीषु प्रत्ययः भवति इति सामान्यतः। औषधि अपि अस्ति, कारणं तत्र वर्ण नीलीति अनाच्छादने अर्थे किम् अस्ति इति तत्र अस्ति खलु। अनाच्छादने अर्थे किम् अस्ति, तर्हि तत्र एवमस्ति। तत्र नील्या रक्ता शाटी इत्यर्थः। नील्या रक्ता, तत्र पश्यतु वर्णवाची अस्ति नील्या, तत्र नीली इति तत्र अस्ति। नील्या रक्ता शाटी इत्यर्थः। एवं प्रयोगः। अनाच्छादनम् अस्ति, शाटी अनाच्छादनं। तत्र नील्या रक्ता
स्वाडि इत्यर्थः नील्या अन्वक्तव्यः इति अन् प्रत्ययान्तः तत्र एकं वार्तिकमपि अस्ति तत्र वार्तिकमेवमस्ति किञ्चित् तत्र किञ्चित् विवरणं द्रष्टव्यमस्ति अनाच्छादने इति अस्ति खलु यत्र तत्र सीमितमस्ति कुत्र कुत्र सीमितमस्ति अनाच्छादनम् इत्युक्ते तत्र एवमस्ति सर्वत्र ङीष् भवति इति नास्ति अनाच्छादने सर्वत्र ङीष् भवति इति नास्ति तत्रापि तत्र मर्यादितमस्ति वार्तिकं तत्र अस्ति नीलशब्दात् औषधि अर्थे अनन्तरम् इति तत्र अस्ति नीलाद् औषधौ च इति पुनरेकवारं तत्र पूर्णं वाक्यं पश्यतु तत्र नील्या रक्ता शाटी इति अस्ति तत्र एकः प्रयोगः नील्या रक्ता शाटी इति नीलशब्दः तत्र टाप् प्रत्ययः भूत्वा तत्र नील्या इति नीष् तत्र न भवति तत्र तिष्ठतु अहं वदामि नीलाद् औषधौ इति एकं वार्तिकं नीलाद् औषधौ इत्यस्य नीलशब्दाद् औषधि अर्थे ङीष् प्रत्ययः भवति इति तत्र किं करोति अनाच्छादनेपि न सर्वत्र किन्तु नीलाद् औषधौ इति तत्र प्रतिपादयति अर्थात् अनाच्छादनम् इत्यर्थे अनाच्छादनम् आच्छादनात् भिन्नं यदा यदा वयं ब्लैंकेट इत्यादि यत्किमपि आच्छादनं करोति तस्मात् भिन्नं परन्तु तत्रापि तस्मात् भिन्न सर्वेषु अर्थेषु अयं प्रयोगः नास्ति इति वार्तिककारः तद् इतोपि किञ्चित् सीमितं करोति सः किं वदति तत्र अनाच्छादनेपि न सर्वत्र किन्तु नीलाद् औषधौ इति अस्ति केवलम् औषधि अर्थे नीलशब्दस्य प्रयोगः भवति चेत् ङीष् प्रत्ययः भवति इति उक्तं तर्हि तत्र नीली इति औषधिविशेषः इत्यर्थः नीली इत्युक्ते औषधिविशेषः पुनः इतोपि एकं वार्तिकं सः कृतवान् प्राणिनि च प्राणिवाचकशब्दाः भवन्ति प्राणिनि च तत्रापि किं भवति तत्रापि ङीष् प्रत्ययः भवति कस्मिन् अर्थे प्राणि इत्यर्थे नीली गौः इति प्रयोगः नीली गाय तदहम् उक्तवान् तर्हि औषध्यर्थे अनन्तरं कस्मिन् अर्थे प्राणिविशेषे अर्थे नीलशब्दात् ङीष् भवति इति वार्तिककारः अन्य अर्थेषु न भवति अनाच्छादनम् इत्युक्ते बहु अर्थाः सन्ति तत्र न भवति अनन्तरं संज्ञाया यदि कस्यापि नाम अस्ति कस्यापि बालिकायाः नाम नीला इति स्थापितं तर्हि नील इति तत्र वैकल्पिकमस्ति ङीष् तत्र नीली इति प्रयोगः अपि भवितुमर्हति नीला इति अपि नाम स्थापयितुं शक्नोति अर्थात् नीली अपि नाम भवितुमर्हति टाप् प्रत्ययान्त नीला अपि भवितुमर्हति कारणं नीलशब्दात् संज्ञायां वा इति वार्तिकेन तत्र विकल्पेन ङीष् प्रत्ययः तर्हि नीली इति रूपं भवति यदि यदि तत्र ङीष् नास्ति ङीष् अभावपक्षे अजाद्यतः टाप् इति टाप् प्रत्ययः भवति तर्हि किं भवति नीला इति भवति तर्हि कस्यचित् नाम अस्ति चेत् नीली इत्यपि प्रयोगः अस्ति नीला इत्यपि प्रयोगः अस्ति एवं तत्र एवं वार्तिकत्रयं नीलाद् औषधौ प्राणिनि च संज्ञायां वा इति तदेव अहं पूर्वम् उक्तवान् तत्र भवतां पुरतः किम् उक्तवान् आसम् अहं तत्र अनाच्छादनं वस्त्रभिन्नं गवादिकम् इत्यर्थः तत्र एवम् अस्ति नीलाद् औषधौ प्राणिनि च इति तदेव तद् अग्रे वदति इति कृत्वा नील्या रक्ता इति
नील्या ओषध्या रागविशेषं प्राप्ता इत्यर्थः। तत्र इतोपि पूर्वमेकं वाक्यं वयं पठितवन्तः। किमस्ति? नील्या रक्ता शाटिका इति। एतत् पश्यतु, तत्र तेन रक्तं रागादिति वयं पठितवन्तः। एतत् तद्धितप्रकरणे तेन रक्तं रागादित्यत्र तत्र इदं वार्तिकम् अस्ति। तेन रक्तं रागादिति नीली इति शब्दात् अन् प्रत्यये सति यस्येति च इति अकारलोपे नील इति शब्दः तत्र तस्य नीली यस्येति च इति लोपे नील शब्दः तस्य नीली रक्तवाचकस्य विशेषणांशे ओषधिवाचकत्वसत्त्वाद् नीलादौषधत्वात् प्राणिनि च इति नियमे सत्यपि नीशः प्राप्तेः तन्निवृत्त्यर्थम् अनाच्छादनग्रहणम् इति भावः इति किञ्चित् दीर्घं विवरणमस्ति। अत्र अनाच्छादनम् इति तत्र किमर्थं स्थापितम् इति तत्र एवमस्ति। अनाच्छादनार्थे इति ग्रहणं किमर्थम् इति तत्र एकं किञ्चित् विवरणं दत्तमस्ति। भवन्तः द्रष्टुं शक्नुवन्ति कथमस्ति तत्र मनोरमा वदति इति। किञ्चित् विवरणं करिष्यामि। तत्र एवमस्ति, नील्या पूर्वमुक्तं नीलशब्दात् औषधि इत्यर्थे प्राणि इत्यर्थे एव तत्र नीष् प्रत्ययः भवति इति अग्रे वक्ष्यमाणत्वात् इत्यर्थः। तेन अग्रे एतद् वार्तिकमस्ति इति मत्वा कृत्वा पूर्वम् इयं चर्चा अस्ति। तेन कारणेन अहं प्रथमं तद् वार्तिकम् उक्तवान्। अन्यथा भवन्तः इदानीम् अग्रे किं वदेति इति भवन्तः कुत्र जानन्ति? तर्हि इदानीं भवन्तः वार्तिकानि पठितवन्तः, तर्हि तस्य आधारेण अयं प्रश्नः। कारणम् अग्रे किम् उक्तं? नीली शब्दात् औषधार्थे अनन्तरं प्राण्यार्थे संज्ञार्थे किं भवति इति उक्तं? नीष् प्रत्ययः भवति इति अस्ति। तर्हि अत्र कथं प्रयोगः भवति? नील्या रक्ता शाटिका इति प्रयोगः कथं भवति इति प्रश्नः। तत्र नील्या रक्ता शाटी इति तत्र एवमस्ति। नीली इति अनाच्छादनं चेत् नीला अन्या, तर्हि नील्या रक्ता शाटी इति कथं प्रयोगः इति तत्र इति तस्य अर्थः नीला इत्य। तर्हि नील्या अन्वक्तव्यः इति अन्, तस्य विषये किञ्चित् विवरणं करोति तत्र इदानीं। तेन रक्तं रागाद् इत्यत्र इदं वार्तिकमस्ति। किं वार्तिकं? नील्या अन्वक्तव्यः इति। नील्या अन्वक्तव्यः इति एकं वार्तिकं तत्र तस्य विवरणमेव अस्ति। पश्यतु, नीली शब्दात् अन् प्रत्यये, नीली शब्दात् अन् प्रत्यये सति यस्येति च इति लोपे किं भवति? नील इति भवति। नीलशब्दः व्युत्पद्यते। सत्यं, नीली इति शब्दः, नीली शब्दात् अन् प्रत्ययः भवति चेत् नीलशब्दः तस्य नीली रक्तवाचकस्य विशेषणांशे ओषधिवाचकत्वसत्त्वात्, तत्र ओषधिवाचकत्वम् अस्ति। तस्मात् नीलादौषधौ प्राणिनि च इति नियमे सत्यपि नीशः प्राप्तेः तत्र किं भवति? निवृत्त्यर्थम् अनाच्छादनग्रहणम् इति भावः इति। अर्थात् नीलाद औषधौ प्राणिनि च इति नियमे सति नीष् तत्र प्राप्ति भवति। तस्मात् तस्य निवृत्त्यर्थं सूत्रे अनाच्छादनम् इति शब्दस्य ग्रहणम् इति तत्र उक्तम्। तर्हि तत्र एवम् अन्यापि चर्चा अस्ति, परन्तु तत्र सारांशः मया प्रतिपादितः, तावत् पर्याप्तम् इति मन्ये इदानीं। तर्हि तावत् उक्त्वा इदानीम् अन्यशब्दानामपि वयं पश्यामः। तर्हि प्राणिनि च अत्र मुख्यतः किं ज्ञातव्यमस्ति? नीलशब्दात् प्राणि अर्थे अनन्तरम् औषधार्थे अनन्तरं संज्ञार्थे विकल्पेन नीष् प्रत्ययः भवति इति एतस्य सारांशः प्रयोगदृष्ट्या। अन्यत् सर्वं पार्श्वे स्थापयतु। अग्रिमं कुशी इति शब्दः अयोविकारश्चेत् इति अस्ति। कुशी इति शब्दः अयोविकारः अर्थात् लोहेन निर्मित, यदा वयं वदामः खलु, किं वदति, जावलिन् इत्यादिकं भवति खलु, तस्य कुशी इति प्रयोगः। यदा
कुन्तादिकं भवति खलु यदा युद्धक्षेत्रे तत् कुन्तम् इति भवति किं वदति भवन्तः तस्य फाल् इति किमपि वदति तत्र हिन्दी भाषायां फाला फेक् इत्यादिकं वदति खलु यदा जावेलिन् थ्रो इत्यादिकं भवति तादृश आयुधविशेषः तदुपकरणविशेषः कुशी इत्युच्यते तस्य नाम कुशी इति अस्ति एवमेव भिन्न भिन्न उपयोगं करोति यदि तादृश अयोविकारः चेत् यदि लोहेन निर्मितम् अस्ति चेत् नीष् प्रत्ययः भवति कुशी इति प्रयोगः भवति लोहेन निर्मितमस्ति चेत् लोहनिर्मितमस्ति चेत् कुशी इति प्रयोगः भवति यदि लोहनिर्मितं नास्ति अयोविकारः नास्ति तर्हि कुशा इति प्रयोगः भवति कुशा अन्या तत्र कुशा अन्य तस्मात् भिन्नार्थे तु टाप् प्रत्ययः भवति अयोविकारः इत्यर्थे नीष् प्रत्ययः भवति कुशी इति प्रयोगः भवति कुशा नीष् कुशी अन्येषु अर्थेषु किं भवति कुशा इति भवति तत्र औदुम्बर इति फलमस्ति तत्र तस्य किमपि एवं निर्माणं करोति तत्र कुशा इत्युच्यते छान्दोग्योपनिषदि तस्य प्रयोगः अस्ति छन्दोगाः स्तोत्रीय गणनार्थान् औदुम्बरान् शङ्कून् कुशा इति व्यवहरति इति अस्ति अर्थात् ते किं कुर्वन्ति छान्दोग्ये प्रस्तोतातु कुशा कारयेत् इति मन्त्रमस्ति छान्दोग्योपनिषदि तत्र एतत् सर्वं मनोरमायाम् अस्ति पश्यतु छान्दोगसूत्रे प्रस्तोतातु कुशाः कारयेत् यज्ञस्य वृक्षस्य खतिरस्य दीर्घसत्रे श्वेके प्रदेशमात्रीः कुशपृष्ठास्त्वत्स एवं प्रसिद्धः तत्र एतस्मिन् अर्थे तत्र कुशा इति प्रयोगः अस्ति कुशा इति ताबन्तशब्दस्य प्रयोगः औदुम्बरस्य किमपि स्वीकृत्य तत्र गणनार्थं स्थापयन्ति एकैकं मन्त्रम् उच्चार्य तदेकं स्थापयति यदा तत्र वयं मालादिकं कुर्मः खलु जपार् यदा संख्यागणनाय तथा किमपि अस्ति तत्र प्रयोगः अस्ति इति तत्र कुशी इति प्रयोगः भवति तर्हि एवं शब्दः एवं कुशी अनन्तरं कुशा अयोविकारः अस्ति कुशी यदि अयोविकारः नास्ति अन्येषु अर्थेषु कुशा इति प्रयोगः भवति स्त्रीलिङ्गे एवं तत्र पुनः अग्रिमः शब्दः कामुकी इति शब्दः कमुकान्तौ इति अस्ति तर्हि तत्र तस्मात् तत्र किं भवति यदि तत्रापि एवमस्ति कामुका इति प्रयोगः अपि अस्ति कामुकी इति प्रयोगः अपि अस्ति कमुकान्तौ इति तत्र उकन्यप्रत्ययान्तः शब्दः तत्र कमुकान्तौ इति धातोः लशपदपदस्था इति तत्र उकन्यप्रत्ययान्तः शब्दः अस्ति कामुक इति शब्दः तर्हि कामुका इत्यपि प्रयोगः अस्ति कामुकी इत्यपि प्रयोगः अस्ति यदि तत्र एवमस्ति मैथुनेच्छा इति तत्र उक्तमस्ति यदा एका भवति एकेन पुरुषेण सह सम्बन्धः भवति तस्य शारीरिकसम्बन्ध इच्छा भवति मैथुने इच्छा भवति तर्हि सा कामुकी इत्युच्यते परन्तु एका एवम् इच्छति धनादिकमिच्छति तत्र धनादिकमिच्छति चेत् कामुका इति प्रयोगः भवति इति कामुकी भिन्ना अस्ति कामुका भिन्ना अस्ति इति यदि मैथुने इच्छा अस्ति तर्हि कामुकी इति प्रयोगः नीष् प्रत्ययान्तः शब्दः यदि धनादिषु इच्छा अस्ति चेत् तत्र तु किं भवति तत्र कामुका इति टापन्तशब्दः तत्र भवति एवं तत्र कमुकान्तौ इति तत्र कामुकः कामुकी इति उभयदापि अस्ति कामुकः कामुकी इति तत्र स्त्रीत्वविवक्षायां कामुकी इति भवति परन्तु पुरुषे तु कामुकः इति एक एव रूपमस्ति तत्र भिन्नरूपं नास्ति एकः एव अस्ति यदि एतद् विपरीतमपि भवितुम् अर्हति खलु एकां मैथुनेच्छया पश्यति
इति सोऽपि कामुकः यः यः धनादिकं प्राप्तुम् इच्छति चेत् सोऽपि कामुकः अस्ति। तत्र एक एव शब्दः अस्ति। स्त्रीलिङ्गे तु शब्दद्वयमस्ति। कामुकी इत्यपि शब्दः अस्ति, कामुका इत्यपि शब्दः अस्ति। मिथुनेच्छा अस्ति अस्याः इति, सा इति मिथुनेच्छावती इत्यर्थे तत्र कामुकी इति शब्दः। अग्रिमः शब्दः कबरी इति शब्दः। अन्तिमः शब्दः कबरी इति। कबरी इति शब्दः कथमस्ति? केशानां सन्निवेशः चेत् कबरान्या इति चित्रा इत्यर्थः इति अस्ति। केशवेशेषु इति अस्ति। कस्मिन् अर्थे कबरी इति प्रयोगः? तत्र यदि केशवेश, यदा केशवेश इत्युक्ते येषां केशाः सन्ति तेषां विषये वदति। केशानां यदा भिन्न भिन्न प्रकारेण बन्धनं कुर्वन्ति खलु, केशभूषादिकं कुर्वन्ति। वस्तुतः यदि तादृशं करोति चेत् तत् कबरी इति, कबरशब्दात् तर्हि तादृशं कृतवती इत्यर्थे कबरी इति प्रयोगः भवति केशभूषादि विषये। अर्थात् यदि तत्र केशादि बन्धनं तत्र एवमस्ति, तस्मिन् अर्थे केशवेश इत्युच्यते। केशवेश इति तस्य नाम अस्ति। तावदेव अस्ति। तत्र केशवेश इत्यर्थे ङीष् प्रत्ययः भवति, कबरी इति भवति। भिन्नार्थे तु कबरा इति। कबरा इति वर्णः। कबरा इति यदा वयं चित्रवर्णः, लोकव्यवहारे चित्कबरा इति वदति। लोकव्यवहारे चित्कबरा इति वदति चित्रवर्णः। चित्रवर्णः तस्य स्त्रीलिङ्गे तु कबरा इति भवति। अर्थात् अन्यर्थे केवलं केशवेश इत्यर्थे तस्य प्रयोगः एवं ङीष् प्रत्ययान्तः भवति। एवम् एतेषु अर्थेषु इदानीं सर्व उदाहरणानि अत्र इदानीम् अस्माभिः चर्चितानि। पुनरेकवारं सूत्रं जानपदगुण्डकोडस्थलभाजनागकालनीलकुशकामुककबरात् कृत्यमत्रावपना कृत्रिमाश्राणा मुककबरात् प्रत्यमत्रावपना कृत्रिमाश्राणा तुल्यवर्णानाच्छादनायो विकार मैथुनेच्छा केशवेशेषु इति एतावदुक्त्वा वयम् इदानीम् अस्माकम् अग्रिमं सूत्रं प्रति वयम् अग्रे गच्छामः। तत्र अग्रिमं सूत्रं शोणात् प्राचाम् इति अग्रिमं सूत्रम्। शोणात् प्राचाम्। द्विपदं सूत्रम्। शोणात् प्राचाम् इति द्विपदं सूत्रम्। शोणात् इति पञ्चमी एकवचनं, प्राचाम् इति षष्ठी बहुवचनं। तत्र प्राचाम् शोणात् ङीष् इति अनुवर्तते। ङीष् अनुवर्तते, ङीष् प्रत्ययः भवति इत्यर्थः। अनुपसर्जनात् शोणात्, शोणशब्दात्, शोण इति रोहितो लोहितो रक्तः शोण कोकनदच्छवि इति अमरकोशे। यदा यदा शोणशब्दस्य अर्थः यदा रक्तकमलमस्ति खलु, तादृश रक्तवर्णः तदेव शोण इति शोणोधावति इति तत्र व्याकरणं ये पठितवन्तः तत्र कुत्रचित् लक्षणविषये यदा चर्चायां तत्र परमलघुमञ्जुषा वा कुत्रचित् शोणोधावति इति तत्र एकम् उदाहरणम् उक्तमस्ति। तत्र कथं तस्य प्रयोगः लक्षणार्थे इति ङीष् इति ङीष् प्रत्ययः अनुवर्तते। तर्हि शोणशब्दात् वैकल्पिकमस्ति। शोणशब्दात् प्राचाम् आचार्याणां मतेन स्त्रियां ङीष् प्रत्ययः भवति। अर्थात् प्राचामाचार्याणाम् इति मतेन इत्युक्ते प्राग्देशवासी पूर्वदेशे ये वर्तन्ते तेषाम् आचार्याणां
मते ङीष् प्रत्ययः भवति। अन्यत्र तु किं भवति? अन्यत्र अन्येषु किं भवति? अन्येषां मते तत्र टापु प्रत्ययः भवति इति आशयः। शोणशब्दात् प्राचामाचार्याणां मतेन स्त्रियां ङीष् प्रत्ययः भवति इति तत्र उदाहरणं तत्र सिद्धान्तकौमुद्यां विशेषतया किमपि दत्तं नास्ति। शोणात् प्राचामिति मनोरमा रोहितो लोहितो रक्त शोण कोकनतच्छविः इति अमरकोशः। पर्यायशब्दाः रोहितः लोहितः रक्तः शोणः कोकनतः इत्यादि कोकनतच्छवि इत्यादि तत्र वर्णानां तत्र शोणशब्दात् अस्तु स्वरविषयः अस्तु। शोणशब्दात् वर्णवाची अस्ति। तत्र आद्युदात्तशब्दः तत्र वस्तुतः एवं भवति। अन्यतो ङीष् इति सूत्रेणापि अत्र किं भवितुमर्हति? ङीष् प्रत्ययः भवितुमर्हति शोणशब्दात्। वयं पठितवन्तः इदानीम् अन्यतो ङीष् इति। अन्यतो ङीष् इति सूत्रेण तत्र प्राप्तमस्ति अत्र ङीष् प्रत्ययः भवितुमर्हति। तर्हि तत्र सिद्धे सत्य आरम्भः नियमः। अत्र अन्यतो ङीष् इति सूत्रेणैव अत्र किं प्राप्तुमर्हति? ङीष् प्रत्ययः भवितुमर्हति। तत्र किमस्ति? वर्णवाचित्वात्। तत्र एवम् अस्ति खलु, वर्णवाची शब्दानां तु वयं दृष्टवन्तः न पूर्वमेव। वर्णवाची शब्दानां विषये अस्माभिः चर्चा कृता अस्ति। किमस्ति तत्र सूत्रं वदतु? किं भवति? तोपदात् तोनः इति उक्तं खलु। तर्हि तदनन्तरं पुनः अन्यतो ङीष् इति वर्णाद् अनुदात्तात् तोपदात् तोनः इति वयं पठितवन्तः। तदनन्तरं तत् तोपदः नास्ति, तर्हि अन्यतो ङीष् इति सूत्रेण ङीष् प्रत्ययः भवति इत्यपि अस्माभिः पठितं। तर्हि अत्र ङीष् प्रत्ययः तु भवत्येव। ङीष् प्रत्ययः तेन सूत्रेण भवति। वर्णवाची शब्दः एषः शोणशब्दः। तर्हि तत्र किमस्ति? तथापि अन्यतो ङीष् इति सिद्धेपि तत्र इदं सूत्रम् एवमस्ति। प्राचामेव ङीष् न अन्येषामिति नियमार्थम्। अर्थात् अन्यतो ङीष् इति सूत्रेण ङीष् प्राप्ते सति नियमः क्रियते। यदि ङीष् भवति तर्हि तत् केवलं केषां कृते भवति? प्राग्देशीय आचार्याणां मते एव अस्ति। अन्यत्र तु नीला इत्येव शोणा इत्येव प्रयोगः भवति। प्राग्देश आचार्याणां मते तत्र ङीष् अस्ति इति नियमः क्रियते अनेन सूत्रेण। शोणात् प्राचाम् इति एकया दृष्ट्या एतत् सूत्रं नियमसूत्रम् अस्ति। इति सूत्रापेक्षया एतस्य नियमत्वम् अस्ति। तदेव इदानीम् अन्वयः शोणात् ङीष् प्राचां मते इति सूत्रस्य अन्वयः आशयः। शोणशब्दात् तत्र प्रक्रिया इति शोणशब्दात् ङीष् प्रत्ययः विकल्पेन भवति। शोण इति शब्दः शोणशब्दात् विकल्पेन ङीष् प्रत्ययः भवति चेत् तत्र किं भवति? यस्येति च इति सूत्रेण तत्र किं शोणशब्दस्य तत्र अकारस्य लोपः भवति। शोण इति भवति, इ भवति। तदनन्तरं तत्र मिलित्वा शोणी इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययः तत्र शोणी इति प्रथम एकवचनं रूपं शोणी इति। शोणशब्दात् तत्र टाप् प्रत्ययः भवति चेत् शोण आ तत्र किं भवति? शोणा इति भवति। तस्मात् सुप्प्रत्ययस्य पुनः तत्र एवं शोणा एवं इति एतत् सूत्रं तत्र समाप्तं। लघुसूत्रमस्ति शोणात् प्राचाम् इति। अग्रिमं तर्हि शोणात् प्राचाम् इति
तत्र एवम् एतत् जातं शोणात् प्राचाम् इति सूत्रमत्र सम्पन्नम्। अग्रिमं सूत्रमस्ति वोतो गुणवचनात् इति सूत्रमस्ति। वोतो गुणवचनात् इति अग्रिमं सूत्रम्। क्रमशः चलति सूत्राणि क्रमशः चलन्ति। तेन इदानीं नेक्स्ट् वोतो गुणवचनात् वा इति अव्ययम्। उतः इति पंचमी एकवचनम्। उकारान्त इति उकारान्तात् इत्यर्थः। उतः इति उकारान्तात् इत्यर्थः। उतः गुणवचनात् पंचमी एकवचनम्। गुणवचनात् इति पंचमी एकवचनम्। उकारान्तात् गुणवचनात् इति तत्र अन्वयः भवति। उकारान्तात् उतः गुणवचनात् इति अन्वयः भवति। ङीष् इति अनुवर्तते। वैकल्पिकं सूत्रं वा इति विकल्पेन, अर्थात् उतः गुणवचनात् वा ङीष् स्यात् इति तत्र वार्तिकस्य सूत्रस्य अर्थः। किमस्ति? उतः उकारान्तात् गुणवचनात्, गुणवाची शब्दः, गुणवचनं नाम किमस्ति इति वयं पश्यामः। तत्र एवमस्ति खलु, किमस्ति गुणवचनं नाम वयं जानीमः, तत्र द्रव्य गुण जाति क्रिया इति अस्ति खलु। जाति द्रव्य इदानीम् अस्ति खलु, तत्र एवं द्रव्य गुण क्रिया इत्यादिकमस्ति। भिन्न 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 अर्थाः तत्र उक्ताः अस्ति। तस्मिन् विषये अहं चर्चां करिष्यामि। तत्र अस्माकं शास्त्रे वयं कस्मिन् अर्थे एतस्य प्रयोगं कुर्मः इति विवरणम् अहं करिष्यामि। उतः गुणवचनात् वा ङीष् स्यात् इति अस्ति। तत्र प्रत्ययः परश्च अद्युदात्तश्च ज्ञाप्रातिपदिका स्त्रियां स्वीतोविवक्षायाम् इति तत्र एतत् सर्वम् अनुवृत्ति अस्ति। तत्र गुणमुक्तवान् इति गुणवचनः, अर्थात् यस्मिन् येन शब्देन गुणं प्रतिपादयति, गुणम् उक्तवान् इत्यर्थे गुणवचनः इति प्रातिपदिकात् इति अनुवृत्ति वा उत इति चेतः। उतो गुणवचनस्य प्रातिपदिकस्य विशेषणात् तदन्तविधिः। तर्हि उतः गुणवचनस्य प्रातिपदिकस्य विशेषणात् तदन्तविधिः अस्ति, अर्थात् उकारान्तात् इत्याशयः। उकारान्तात् विकल्पेन ङीष्। विकल्पेन किं भवति? ङीष् स्यात्। तर्हि एतत् सामान्यतः एतस्य सूत्रस्य सामान्यतः अर्थः। तत्र उदाहरणमस्ति, अहं करिष्यामि एतस्य विवरणम् इतोपि। एकम् उदाहरणेन वयं पश्यामः। एतत् मृद्वी मृदुः इति रूपद्वयमस्ति। मृदुत्वं नाम कश्चन गुणः। मृदु इति गुणः अस्ति, मृदुः इति गुणः अस्ति इति कृत्वा तत्र किं भवति? मृदु शब्दात् तत्र ङीष् प्रत्ययः भवति। मृदु इति गुणः मृदु इति शब्दः, तस्मात् अनेन सूत्रेण वोतो गुणवचनात् इति विकल्पेन ङीषु प्रत्ययः मृदु इ इति भवति। मृदु इ इति भवति चेत् तत्र किं भवति? उकारस्य यणादेशः भवति चेत् तत्र किं भवति? मृद्वी इति भवति। मृद्वी इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययस्य हल्ङ्यादिलोभे तत्र मृद्वी इति प्रथम एकवचनं। यदि ङीष् नास्ति तर्हि तत्र गुणः एवमेव भवति, मृदुः इति भवति। मृदुः इति भवति। एवं तस्य उदाहरणं पटुः, पट्वी, पटुता इति पटुत्वं गुणः अस्ति। तर्हि पट्वी इति प्रयोगः अस्ति, तत्र पटुः इति प्रयोगः अस्ति। काशिकायां तदुदाहरणं दत्तमस्ति, पश्यतु। पटुः, पट्वी, पटुः, मृद्वी, मृदुः इति तत्र उदाहरणद्वयं तत्र दत्तमस्ति। एतस्य दलप्रयोजनम् अनन्तरं गुणः नाम तस्य वस्तुतः व्याख्या का? गुणः नाम तस्य का व्याख्या इति विषयः अस्ति। अत्र गुण इति उक्तः अस्ति, गुण इति शब्दः प्रयुक्तः।
तर्हि वस्तुतः तस्य पारिभाषिकः अर्थः कः स्वीकरणीयः इत्यादि विषये वयं श्वः अग्रिमे अस्माकं वर्गे वयं चर्चां कुर्मः इति वयम् अत्र इदानीं स्थगयामः। शान्तिमन्त्रं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवाद। धन्यवाद महोदय। धन्यवाद महोदय।